स्य सुखदं च सुरद्रुवं पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुंडलादि विभूषितं सर्वदा भीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुंगाम्भोदितरंगस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं रूपोत्तमैः धूपदीपादि नैवेद्यैः पंचखाद्यैश्च शक्तितः भजामि श्री हनुमन्तं हेमकांति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वांछितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुवम् पीनवृत्त महाबाहुं सर्वशत्रुनिबर्हणं नानारत्न समायुक्त कुंडलादि विभूषितं सर्वदा भीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुंगाम्भोदितरंगस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं रूपोत्तमैः धूपदीपादि नैवेद्यैः पंचखाद्यैश्च शक्तितः भजामि श्री हनुमन्तं हेमकांति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वांछितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्या धनार्थी लभते धनम् सर्वधा मास्तु संदेहो हरिस्साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति निरयं ध्रुवम्।